वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पुनंत मनवोधिया पुनंत विश्वायवः जातवेद पवित्रवद पवित्रेण पुनाहिमा शुक्रेण देवदीध्यत अग्ने कृत्वा कृतो गुम्रनो यत्ते पवित्रमर्चसि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनदे देव्यागात् यस्वे भक्वे स्तनवो वीरवृष्टाः त्वयामदन्तस्य नमाद्येषु वयग्स्यामतयोरयीनां वैश्वानरोरभिर्ना पुनातो पादप्राणेन शिरोमयो भोः ध्यावा पृथिवी पयसा पयोभिः नियमावनीतां बृहद्देशविरस्तभिः वरिष्ठे देववर्णभिः अग्ने दक्षैः पुनाहिमा येन देवा अवनदा तेनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरध्येते ऋषिभिः समृतकं रसं सर्वकं सपोतमस्नाति सततं मातरिष्वना पावमानीयोऽर्धेते ऋषिभिः समृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मदोदकं पावमानी स्वस्तयनी ऋषिभिः संवृतो रसः ब्राह्मणे हिदं पावमानी द्विषन्तनः इमं लोकमतो अमं कामान् समर्थयन्तनः देवैः समावृताः पावमानी स्वस्तयनी सुदुगादिगुरुदः
ऋषभिः संवृतो रसः ब्राह्मणेषु हितं येन देवा पवित्रेण आत्मानं वनदे सदा तेन सहस्रधारेण पावमान्यपनन्तमा प्राजापत्यं पवित्रं सदोद्यामगम्भिरन्मयं तेन ब्रह्मविदो वयं पोदं ब्रह्म पुनीमहे इन्द्र सोमसत्यावरण समीच्या यमो राजा प्रमनादिपनादमा जातवेदा मूर्धयन्त्यापनात् भूर्भुवस्वः तच्छंयोरावृणीमहे गातुं विघ्नाय गातुं विघ्नपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातुभेषजं सन्नो अस्तुब्धिपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः स्वर्गत्वामिश्रा देवेभिराधं राजे मनप्रदिशं प्रेहे विद्वानग्नेरग्ने पुरो अग्निर्भवेह कृष्णा आशादेद्या नो विभाग्योर्जन्न धेहि द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोहमन्तरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगामहम् स्वर्यन्तो नापेक्षन्त आद्याग्निरोहन्ति रोदसे यज्ञञ्च विश्वतो धारज्ञसु विद्वाग्सोविते निरे अग्ने प्रह प्रथमो देवयताञ्चक्षुः देवानामुतमर्त्यानाम् यक्षमाणा भृगोभिः सजोषा स्मारयन्तु यजमाना स्वस्ति नग्दोषा सा समानसा विरोपधापयत् शिशुमेकज्ञसमीचे यावाक्षमा रुक्मो अन्तर्विभाति देवा अग्निन्धारयन्द्रविनोदाः अग्नेः सहस्राक्षशतमूर्धन् क्षतन्ते प्राणाः सहस्रं यानाः
त्वज्ञसहस्रस्य राययेशिष तस्मै देविधेमवाजाय स्वाहा सुपर्णोऽधिगरुत्मान् पृष्ठे पृथिव्यासेदा भासान्तरक्षमा प्रणज्योतिषादिवमुत्तभानतेजसा दिश उद्रग्हा आजुक्वान सुप्रतेकः पुरस्तादग्ने स्वं योनिमासे दशाधुया अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानस्य सेदता ताज्ञसावितुर्वरेण्यस्य चित्रामाहं वृणे सुमतिं विश्वजन्याम् यामस्य कण्वो अदोहत्प्रपेणाज्ञसहस्रधारां पयसा महेङ्गाम् विधेम ते परमे जन्मन्नग्ने विधेमस्तोमैरवरे सधस्थे यस्माद्योनेः रुदारे धाय जेतं प्रत्ये हवेज्ञे जुहुरे समिध्ये प्रद्धो अग्ने देदे पुरोणोजस्रया सोर्म्याः यविष्ठां स्वाज्ञशश्वन्त उपायन्ति वाजाः अग्नेतमद्यास्मन्नस्तोमे क्रतुम् अभद्रज्ञ हृदिस्पृशम् हृद्यामातवोहेः चित्यञ्जामि मनसा घृतेन यथा देवा इहागमन् वेदिहोत्रारता वृधाः पत्ये विश्वस्य भूमानो जुहोमे विश्वकर्मणे विश्वाहादाभ्यज्ञ हविः सप्तते अग्ने समिध सप्तजिह्वा सप्तर्षय सप्तधाम प्रियाणे सप्तहोत्रा सप्तधात्वा यजन्त सप्तयोने सा प्रणस्व घृतेन स्वाहा शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माज्ञश्च शुक्रश्चारतपाश्चात्यज्ञः हेदृञ्चान्यादृञ्च सदृञ्च प्रते सदृञ्च मितश्च सम्मेतश्च सभराः ऋतजिच्च सत्यजिच्च सेनजिच्च सुषेणश्च अन्ते मित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधारयः ये दृक्षास यथादृक्षास ओषणः सदृक्षास प्रते सदृक्षास एतना मितासश्च सम्मेतासो नो अद्य सभारसो मरुतो यज्ञ अस्मिन् स्वता वाग्श्च प्रघासे च सान्तपनश्च गृहमेधि च केले च शाके च ज्येषे इन्द्रं देवेर्विशोः मरुतो नो वर्त्मानो भवन्यथेन्द्रं देवे विशोः मरुतो नो वर्त्मानो भवन् एवमिमै यजमानं देवेश्च विशोः मानुषे सा नो वर्त्मानो भूयासुः यमग्नस्तनमोर्जस्वन्तं धयापां प्रपेणमग्ने शरीरस्य मध्ये घृतं दुहाः नामदेदिञ्जनायाज्ञमाहिज्ञसर परमे व्योः मन् यमग्नस्तनमोर्जस्वन्तं धयापां प्रपेणमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञ सदा नमावेशस्व घृतं मे मिक्षे घृतमस्य योनिर्घृते श्रुतो घृतं वस्य धाम अनश्वधमावाहमादयस्व स्वाहा घृतं वृषभवक्षि हव्यं समुद्रादोर्मिर्मधो मा उदारदुपाज्ञसुना समामृतत्वमानट घृतस्य नाम गुह्यं यदस्ते जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रभ्रवामा घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्माशनवच्छस्य मानं चतुशृङ्गोपमेद्गौर एतत्
चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्ष सप्तहस्तासो अस्य सुधा बद्धो वृषभोरोरवेति महो देवो मर्त्या आविवेश वृधा हितं पणिभर्गुह्यमानङ्गवे देवासो घृतमन्वाविन्दन् इन्द्रयकज्ञसूर्ययकञ्जजानवेणादेकज्ञस्वधया निष्ठादक्षो एता अर्षन्ति हृद्यात्समुद्राच्छतव्राजा रिपुनानावचक्षे घृतस्य धारा अभिजाकशे हिरण्ययो वेतसो मध्योऽसा सम्यक् श्रावन्ते सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्षन्त्योर्मयो उग इव क्षिपणोरिषमाणाः सिन्धोरिव प्राध्वनेशो घनासो वातप्रमेयः पदयन्ति यक्वाः मृतस्य धारा अरुषो न वाजे काष्ठाभिन्दन्योर्मभे पिन्वामाणः अभिप्राबन्धसमान वयोषाः कल्याण्यस्मय मानासो अग्निम् घृतस्य धारा समिधो न सन्तता जोषाणो हर्यति जातवेदोः कन्या इव वहत मे तव अञ्जञ्जाना अभिचाकशे मे यत्र सोमस्वयते यत्र यज्ञो घृतस्य धारा अभितत्पावन्ते अभ्यार्षत सुष्ठुतिङ्गव्यमाजिमस्मासु भद्राद्रवेणानि दत्ता इमै यज्ञन्न यत देवता न घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वं भुवनमधिश्रुतमन्तः समुद्रे हृद्यन्तरायोषे अपामनेः केशमिथेय भृतस्तमस्याम मधुमन्दन्त ऊर्मिम् राजश्च मे प्रसवश्च मे प्रयातिश्च मे प्रसेदिश्च मे धेतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पाणश्च मे व्यानश्च मे शोच मे चित्तं च माधेदं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च महात्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थेनि च मे परोज्ञेषु च मे शरीराणि च आयुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्बश्च मे जीवाश्च मे अम्बश्च मे जीवादश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषाश्च मे सुदिनं च मे यज्ञेन कल्पम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे अम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम् चित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मरुद्धं च मरुद्ध्यश्च मे क्लुप्तं च मे क्लुप्त्यश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् यन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विषं च मे महश्च मे संविश्च मे ज्ञात्रं च मे
क्षीरञ्च मे लयश्च मे सोश्च मे प्रशोश्च मे यज्ञेन कल्पन्ताम् चञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवेणञ्च मे भद्रञ्च मे श्लेयश्च मे वशेयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सघ्यश्च मे सपेदश्च मे वृषश्च मे वृष्टिश्च मे जयत्रञ्च ओद्भिद्यञ्च मे यज्ञेन कल्पन्ताम् ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शोषाश्च मे सुदिनञ्च मे यज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतारञ्च मे क्वयावञ्च मे क्षेदञ्च मे अन्नञ्च मे क्षुश्च मे यज्ञेन कल्पन्ताम् व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अश्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखादाश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषञ्च मे त्रपोच मे श्यामञ्च मे लोकञ्च मे यज्ञेन कल्पन्ताम् अग्निश्च म आपश्च मे वेरुधश्च म ओषधयश्च मे कृष्णपत्याश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवा अरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे यज्ञेन कल्पन्ताम् वसो च मे वसतिश्च मे कर्म च मे सद्भ्यश्च मे अर्धश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे
बृहस्पतिश्च महीन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे धाता च महीन्द्रश्च मे त्वष्टाः च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वेः च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे द्योश्च महीन्द्रश्च मे समाश्च महीन्द्रश्च मे नक्षत्राणि च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्नेशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च मे वाग्नेशुश्च मे अन्तर्यामश्च महेन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केः वल्यश्च मे अग्नेशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च मे उपाग्नेशुश्च मे अन्तर्यामश्च महीन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्रेवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसश्च मे वायव्याहानि च मे द्रोणकलशश्च मे व्रावाहानश्च मे धिषवने च मे पोतभृच्च माधवनीयश्च मे वेदिश्च मे बर्हिश्च मे स्वगाकारश्च मे वभृधश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे अर्कश्च मे शौर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दीदिश्च मे दिदिश्च मे द्यौश्च मे अङ्गुलय षट्पारयो दिशश्च मे यज्ञेन कल्पन्ताम् ऋतञ्च मऋतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ओर्वष्ठिवे बृहद्रथन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे च मे नवदश च मे नवदश च एकविज्ञासतिश्च एकविज्ञासतिश्च मे त्रयोः विज्ञासतिश्च मे त्रयोः विज्ञासतिश्च मे पञ्चविज्ञासतिश्च मे पञ्चविज्ञासतिश्च मे सप्तविज्ञासतिश्च मे सप्तविज्ञासतिश्च मे नवविज्ञासतिश्च मे नवविज्ञासतिश्च मे एकत्रिज्ञासश्च मे एकत्रिज्ञासश्च मे त्रयस्त्रिज्ञासश्च मे यज्ञेन कल्पन्ताम् स्वस्तिश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विज्ञासतिश्च मे विज्ञासतिश्च मे चतुर्विज्ञासतिश्च मे चतुर्विज्ञासतिश्च मे अष्टाविज्ञासतिश्च मे अष्टाविज्ञासतिश्च मे द्वात्रिज्ञासश्च मे द्वात्रिज्ञासश्च मे षट्रिज्ञासश्च मे षट्रिज्ञासश्च मे चत्वारिज्ञासश्च मे चत्वारिज्ञासश्च मे चतुश्चत्वारिज्ञासश्च मे चतुश्चत्वारिज्ञासश्च मे अष्टाचत्वारिज्ञासश्च मे यज्ञेन कल्पन्ताम् त्रविश्च मे त्रवे च मे दित्यवाच्च मे दित्यौहे च मे पञ्चाविश्च मे पञ्चावे च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौहे च मे यज्ञेन कल्पन्ताम् पष्ठवाच्च मे पष्ठौहे च मौक्षा च मे वसा च मे ऋषभश्च मे वेषश्च मे नड्वाग्नश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम् आजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा कर्तावे स्वाहा वसावे स्वाहा हर्पदाय स्वाहा अन्ने मुग्धाय स्वाहा मुग्धाय वैनग्नशनाय स्वाहा विनग्नशनान्त्यायनाय स्वाहा अन्त्याय भवनाय स्वाहा
भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्देरान्मित्राय यन्दासीयमानः ऊर्जा त्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पताग् श्रोत्रं यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मनो यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां वृष्ट यज्ञेन कल्पतां ब्रह्म यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ज्योतिर्यज्ञेन कल्पताग् स्वयज्ञेन कल्पतां स्तोमश्च यजुश्च ऋक्ससाम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभोम प्रजापते प्रजा अभोमवेत् स्वाहा वाजस्य नु प्रासवे मातरं महे मधेदिन्नाम वचा साकरामहे यस्यामिदं विश्वं भुवनमा विवेशतस्यान्नो देवः सविता धर्म सा विशके विश्वे अद्य मरुतो विश्व ऊते विश्वे भवन्त्वग्नयः समिद्धोः विश्वे नो देवा अवसागमन्तु विश्वमस्त्वद्रवेणं वाजो अस्मे वाजो न सप्त प्रतिशतस्रो वा परावतः वाजो नो विश्वैर्देवैर्धना जाता इहावतो वाजो नो अद्य प्रसोवादिदानं वाजो देवां ऋतुभिः कल्पयाति वाजो हिमा सर्वा वीरञ्चकार सर्वा आसा वाजपतिर्भवेयम् वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषा वर्धयाते वाजो हिमा सर्वा वीरञ्चकार विश्वा आशा वाजपतिर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषधीभिः सोऽहं वाजज्ञसनेयमग्ने पयः पृथिव्यां पय ओषधीषु पयोऽन्तरिक्षे पयोधाः पयस्वते प्रतिशस्सन्तु मह्यं देवस्य त्वा सवितुः प्रासावेश्विनो बाहुभ्यां ओष्णो हस्ताभ्याम् सरस्वत्यै वाचो यन्त्रेणाग्ने साम्राज्येनाभिषिञ्चामि ऋतधामाग्निर्गन्धर्वः तस्यौषधयोऽप्सरसो मुदो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा पाट्ताभ्यः स्वाहा सज्ञाहितो विश्वसाः मासोर्यो गन्धर्वः तस्यापो अप्सरस ऊर्जो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा पाट्ताभ्यः स्वाहा सज्ञाहितो विश्वसाः मासोर्यो गन्धर्वः तस्य मरीचयोऽप्सरस आयुवो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा पाट्ताभ्यः स्वाहा सुषुम्नः सूर्यरश्मिश्चन्द्रमाः गन्धर्वः तस्य नक्षत्राण्यप्सरसो भेकुरयो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा पाट्ताभ्यः स्वाहा ईशिरो विश्वव्यजावातो गन्धर्वः तस्यापो अप्सरस ऊर्जो नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा पाट्ताभ्यः स्वाहा भुजस्वपर्णो यज्ञो गन्धर्वः तस्य दक्षिणा अप्सरसस्तावा नाम स न इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा पाट्ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वः तस्य ऋक्सामान्यप्सरस एष्टयो नाम स
सन इदं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वाक्ताभ्य स्वाहा सनो भुवनस्य पदे प्रजापते यस्य द उपरे गृहायस्य वेहा अस्मै ब्रह्मणे अस्मै क्षत्राय महिषर्मा यच्छ स्वाहा समुद्रो असि नभस्वानार्द्रदानुष्टम्भोर्मयोभो अभिमावाह्य स्वाहा मारुतो असि मरुताङ्गणशम्भोर्मयोभो अभिमावाह्य स्वाहा अवस्योरसि दुवस्वाञ्छम्भोर्मयोभो अभिमावाह्य स्वाहा आस्ते अग्ने सूर्ये रुजो दिवा मातन्वन्ते तस्मिभिः ताभर्णो अद्य सर्वाभिरुचे जनाय नस्कृते यावो देवा सूर्ये रुजो गोष्ठश्वेषु या रुचाः इन्द्राग्ने ताभिः सर्वाभिरुचन्नो दत्त बृहस्पते विराट् ज्योतिरधारयत् स्वराट् ज्योतिरधारयत् प्रजापतिष्ट्वा साधयतु पृष्ठे पृथिव्या ज्योतिष्मते विश्वस्मै प्राणाय पानाय यानाय विश्वं ज्योतिर्यच्छा अग्ने रुजो दिवा मातन्वन्ते रश्मिभिः ताभर्णो अद्य सर्वाभिरुचे जनाय नस्कृते यावो देवा सूर्ये रुजो गोष्ठश्वेषु या रुचाः इन्द्राग्ने ताभिः सर्वाभिरुचन्नो दत्त बृहस्पते रुचन्नो देहि ब्राह्मणेषु रुचग्राजसु नस्कृते रुचं विश्वेषु शूद्रेषु मयेधेहि रुचारुचम् तत्त्वायामि ब्रह्मणा मन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेळमानो वरुणेह बोध्युरो सज्ञ समान आयुः प्रबोषेः स्वर्णघर्म स्वाहा स्वर्णार्घ स्वाहा स्वर्णशुक्र स्वाहा स्वर्णज्योति स्वाहा स्वर्णसूर्य स्वाहा रोचनो रोचमान शोभन शोभमान कल्याणः
तद्वो वा गाया सुतायि सह च पुरोता यासात्वा आनाय संयत आ हो हाय गावाये ना सा हो वा ये किने तद्वोगाया सुताय सजा पुरो होदा हाय या सत्वानाये संयद्गावे नासो हो हुवा वा कायिनो आये तद्भोगाय सुते सजाये पुरोदाय सत्वाने पुरोदा या सत्वानाये संयत गौवावो वा नासा काहि नो हाये तद्भोगाय सुते सजाये पुरोदाय सत्वनाय संयद्गावे अये ओ आये नासा कायेन ओ वा ये ओम तमाञ्ज्योते सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अदोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा కలకల నవ్వుతోడ కలికి చూపులతోడ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి నీ అలమేలు మంగా కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి నీ అలమేలు మంగా కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి నీ అలమేలు మంగా
బోనమింటిలోన నుండి పొద్దు వద్దు హరికి సేనగా వింత చవులు సేయించి బోనమింటిలోన నుండి పొద్దు వద్దు హరికి సేనగా వింత చవులు సేయించి తానే వడ్డించేనంట తగకీలు గంటు తోడ ఆని పట్టి కాచుకున్నది అలమేలు మంగ తానే వడ్డించేనంట తగకీలు గంటు తోడ ఆని పట్టి కాచుకున్నది అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగ పెద్ద పైడి పీట మీద చక్కగా కూర్చుండి పరిచారకులతో పెక్కు సొమ్ములు నించుక పెద్ద పైడి పీట మీద చక్కగా కూర్చుండి పరిచారకులతో ఉక్కు మీర పనులెల్ల ఊడిగాల వారి చేత అక్కరతో చేయించిని అలమేలు మంగ ఉక్కు మీర పనులెల్ల ఊడిగాల వారి చేత అక్కరతో చేయించిని అలమేలు మంగ కలకల నవ్వు